निसिंहकवचं वक्ष्ये प्रह्लादेनोदितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकम् ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितं बिभृतास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्यालिङ्गितवामाङ्गं विभूतिपिरुपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं सरोजशोभितोरस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चनसङ्काशं पीतनिर्मलवाससं इन्द्रादिसुरमौलिस्तस्फुरन्माणिक्यदीप्तिभिः विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता च विनयात् स्तूयमानं मुदान्वितं स्वहृत्कमलसंवासं कृत्वा च कवचं पठेत् नृसिंहो मे शिरः पातु लोकरक्षार्थसम्भवः सर्वगोपीस्तम्भवासः पालं मे रक्षतु ध्वनिम् नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्मृतिं मे पातु नृहरिर्मुनिवर्यस्तुतिप्रियः नासं मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्यादिभः पातु नृसिंहो रसना मम वक्त्रं पाद्बिन्दुवदनं सदा प्रह्लादवन्दितः सर्वविद्यादिभः पातु नृसिंहो रसना मम वक्त्रं पाद्बिन्दुवदनं सदा प्रह्लादवन्दितः नृसिंहः पातु मे कण्ठं स्कन्धौ भूभरान्तकृत्
दिव्यास्त्रशोभितभुजो नृसिंहः पातु मे भुजौ करौ मे देववरदो नृसिंहः पातु सर्वतः हृदयं योगिसाध्यक्ष निवासं पातु मे हरिः मध्यं पातु हिरण्याक्ष वक्षकुक्षिविदारणः नाभिं मे पातु नृहरिः स्वनाभि ब्रह्म संस्तुतः ब्रह्माण्डकोटयः कट्यां यस्यासौ पातु मे कटिम् गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपधृक् ऊरू मनोभवः पातु जानुनी नररूपधृक् जङ्गे पातु धराभार हर्ता योऽसौ नृकेसरी सुरराजपृथक् पातु पादौ मे नृहरीश्वरः सहस्रशीर्षा पुरुषः पातु मे सर्वशस्तनुम् महोग्रः पूर्वतः पातु महावीराग्रजोऽग्नितः महाविष्णुदीक्षिणेतो महाज्वालस्तु नैतृतौ पश्चिमे पातु सर्वेशो दिशि मे सर्वतोमुखः नृसिंहः पातु वायव्यां सौम्यां भूषणविग्रहः ईशान्यां पातु भद्रो मे सर्वमङ्गलदायकः संसारभयतः पातु मृत्योर्मृत्युर्नृकेसरी इदं नृसिंहकवचम् प्रह्लादमुखमण्डितम् भक्तिमान् यः पठेत् नित्यम्
सर्वपापै प्रमुच्यते। पुत्रवान् धनवान् लोके दीर्घायुसुपजायते। यं यं कामयते कामं तं तं प्राप्नोत्यसंशयम्। पुत्रवान् धनवान् लोके दीर्घायुरुपजायते। यं यं कामयते कामं तं तं प्राप्नोत्यसंशयम्। सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत्। भूम्यन्तरीक्ष दिव्यानां गृहाणां विनिवारणम्। वृश्चिकोरगसम्भूत विशापहरणं परम्। ब्रह्मराक्षसयक्षाणां दूरोत्सारणकारणम्। भूजे वा तालपात्रे वा कवचं लिखितं शुभम्। करमूले धृतं येन सिद्धेयुः कर्मसिद्धयः। देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत्। एकसन्ध्यं त्रिसन्ध्यं वा यः पठेन्नियतो नरः। सर्वमङ्गलमाङ्गल्यम् भुक्तिं मुक्तिं च विन्दति। द्वात्रिंशतिसहस्राणि पठेत् शुद्धात्मनां नृणाम्। कवचस्यास्य मन्त्रस्य मन्त्रसिद्धिः प्रचायते। अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणम्। तिलकं विन्यसेद्यस्तु तस्य गृहभयं हरेत्। त्रिवारं जपमानस्तु दत्तं वार्यभिमन्त्रय च।
प्राशयेद्यो नरो मन्त्रम् निसिंहध्यानमाचरेत् तस्य रोगा प्रणश्यन्ति ये च स्युकुक्षिसम्भवाः किमत्र बहुनोक्तेन नृसिंहसदृशो भवेत् मनसा चिन्तितं यत्तु सत्नच्चाप्नोत्यसंशयम् गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हठन्तं रूपयन्तं तापयन्तं दिवि भुवि दिदिजं क्षेपयन्तं क्षिपिन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं भरन्तं वीक्षन्तं घूर्णयन्तं शरणिकरशतैर्दिव्यसिंहं नमामि। नृसिंहकवचं वक्ष्ये प्रह्लादेनोदितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितं विवृतास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं सरोजशोभितोरस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चनसंकाशं पीतनिर्मलवाससं इन्द्रादिसुरमौलिस्तस्फुरन्माणिक्यदीप्तिभिः विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता च विनयात् सूयमानं मुदान्वितं स्वहृत्कमलसंवासं कृत्वा च कवचं पठेत् नृसिंहो मे शिरः पातु लोकरक्षार्थसम्भवः सर्वगोपीस्तम्भवासः पालं मे रक्षतु ध्वनिं नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्मृतिं मे पातु नृहरिर्मुनिवर्यस्तुतिप्रियः नासं मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः
सर्वविद्यादिपः पातु निसिंहो रसनामम वक्त्रं पाद्विन्दुवदनं सदा प्रह्लादवन्दितः नृसिंहः पातु मे कण्ठं स्कन्दौ भूभरान्तकृत् दिव्यासशोभितभुजो नृसिंहः पातु मे भुजौ करौ मे देववरदो नृसिंहः पातु सर्वतः हृदयं योगिसाध्यश्च निवासं पातु मे हरिः मद्यं पातु हिरण्याच वक्षकुक्षिविदारणः नाभिं मे पातु नृहरे स्वनाभिब्रह्मसंस्तुतः ब्रह्माण्डकोट्यः कट्यां यस्यासौ पातु मे कटिं गुह्यां मे पातु गुह्यां मन्त्राणां गुह्यरूपदृक् ऊरू मे मनोभवः पातु जानुनी नररूपदृक् जङ्गे पातु धराभार हर्ता योऽसौ नृकेसरी सुरराजप्रतः पातु पादौ मे नृहरीश्वरः सहस्रशीर्षा पुरुषः पातु मे सर्वशस्तजुं महोग्रः पूर्वतः पातु महावीराग्रजोऽग्नितः महाविष्णो दक्षिणे तु महाज्वालस्तु नैऋतौ पश्चिमे पातु सर्वेशो दिशि मे सर्वतोमुखः नृसिंहः पातु वायव्यां सौम्यां भूषणविग्रहः ईशान्यां पातु भद्रो मे सर्वमङ्गलदायकः संसारभयतः पातु मृत्योर्मृत्युर्निकेसरी इदं नृसिंहं कवचं प्रह्लादमुखमण्डितं भक्तिमान् यः पठेन्नित्यं सर्वपापैः प्रमुच्यते। पुत्रवान् धनवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्राप्नोत्यसंशयम् सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत् भूम्यन्तरिक्ष दिव्यानां गृहाणां विनिवारणम् वृश्चिकोरगसम्भूत विशापहरणं परं ब्रह्मराक्षसयक्षाणां दूरोसारणकारणम् भूर्जे वा तालपात्रे वा कवचं लिखितं शुभं करमूले धृतं येन सिद्धेयुः कर्मसिद्धयः देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत् एकसन्ध्यं त्रिसन्ध्यं वा यः पठेन्नियतो नरः सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं च विन्दति 32सहस्राणि पठे शुद्धात्मनां नृणां कवचस्यास्य मन्त्रस्य मन्त्रसिद्धिप्रजायते अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणम्।
तिलकं विन्यसेद्यस्तु तस्य गृहभयं हरेत् त्रिवारं जपमानस्तु दत्तं वार्यभिमन्त्रय च प्राशयेद्यो नरो मन्त्रं नृसिंहध्यानमाचरेत् तस्य रोगा प्रणश्यन्ति ये च स्युकुक्षिसम्भवाः किमत्र बहूनोत्तेन नृसिंहसदृशो भवेत् मनसा चिन्तितं यत्तु सत् नच्चाप्नोत्य संशयम् गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं घटन्तं रूपयन्तं तापयन्तं दिवि भुवि द्विजं शोपयन्तं क्षिपिन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं भरन्तं वीक्षन्तं गूर्णयन्तं शरनिकरशतै दिव्यसिंहं नमामि इति श्रीब्रह्माण्डपुराणे प्रह्लादोतक्तं श्रीनृसिंहकवचं सम्पूर्णम्।